मुनित्रयं नमस्कृत्य तदुक्तेः परिभावे च वैयाकरण सिद्धांत कौमुदीयं वगच्छते। इतः प्राक् अस्माकं हलसंधि प्रकरणं समाप्तम्। इतः परं विसर्ग संधि प्रकरणं आरभ्यते। ततः स्वादि संधि इति भवति। तावता अस्माकं पंचसंधि भागः पूर्णतां यच्छति। प्रायः एकविंशति सूत्राणि आहत्य सन्ति, मध्ये कानिचन वार्तिकानि तद्रीत्या अस्ति, एवमस्ति। अतः प्रकृते इदानीं विसर्गसन्धिप्रकरणस्य आरम्भः क्रियते। तस्मात् विसर्गसन्धिप्रकरणे आदौ विसर्जनीयस्य सः इत्युक्त्वा हल्सन्धिप्रकरणे एव प्रसङ्गात् यद् निरूपितमासीत् तदिदानीं पुनः स्मारयति। यतोहि विसर्गसन्धिप्रकरणं किल, तर्हि प्रकरणानुरोधादित्यर्थः। नाम विसर्गसन्धिप्रकरणमेव इदं वर्तते इति हेतोः पूर्वं यः विषयः उक्तः विसर्गसम्बद्धः, तर्हि कुत्र उक्तः इत्युक्ते विसर्जनीयस्य सः इति संस्कृत इत्यादिषु यदा अस्माभिः प्रक्रिया दृष्टा तत्र इदं सूत्रम् आगतमासीत्। तत् संस्मार्य इदानीं तत्र अग्रे गच्छति विसर्जनीयस्य सः, तस्य उदाहरणमपि ददाति। तत्र तु विसर्जनीयस्य सः इति प्राप्ते इत्यादिरीत्या तत्र आसीत्। अस्तु, अत्र तु उदाहरणं लिखति विष्णुस्त्राता इति। विष्णुः त्राता, कः अर्थः आसीत् तत्र विसर्जनीयस्य सः इत्यत्र? खरि विसर्जनीयस्य सः स्यात्, एवं किल? खरि विसर्जनीयस्य सः स्यात् इति कृत्वा तत्र इदानीं पश्यन्तु विष्णुस्त्राता इत्यत्र विष्णुः विसर्गः वर्तते, तदः परत्वेन त्राता इत्यत्र तकारः खर् भवति किल। अतः खरिपरे विसर्जनीयस्य सत्वं भवति, सकारः भवति इति विष्णुस्त्राता इति रूपम् आगच्छति। आरम्भात् यदा द्रष्टव्यं तर्हि विष्णुः कथं सम्पद्यते, विष्णुस्सु इति भवति आरम्भे, सुप्रत्ययः ससूषोरुः इति रुत्वं खरवसानयोर्विसर्जनीयः इति विसर्गः भवति। तदा इदानीं विसर्गस्य सत्त्वविधायकं सूत्रमिदं विसर्जनीयस्य सः इति। इदानीं किमर्थम्? अन्यच्च एकं कारणमस्ति एतत् सूत्र उपन्यासे प्रकृते किं करोति, अग्रे अस्य अनुवृत्तिर्वर्तते अग्रिमसूत्रेषु इति कृत्वा इदमपि एकं प्रयोजनम्। अस्तु, तर्हि अग्रिमसूत्रं वर्तते शर्परे विसर्जनीयः, शर्परे विसर्जनीयः इति। तर्हि शर्परे इति बहुव्रीहि समासः किल, शर्परः यस्मात्। तर्हि अन्यपदार्थः कः? यस्मात् परत्वेन शर् वर्तते इत्युक्ते खरवसानिर्विसर्जनीयः इत्यतः खरि इति अनुवर्तते। अनन्तरं विसर्जनीयस्य इति पूर्वसूत्रात् विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति षष्ट्यन्तम् अनुवर्तते। तर्हि विसर्जनीयस्य खरि शर्परे खरि इति, शर्परे सप्तमी बहुव्रीहि वर्तते इति कारणात् अन्यपदार्थः कः भवति? खर् भवति। तर्हि शर्परे खरि विसर्जनीयस्य किं भवति? प्रकृते लिखितं सूत्रे एव विसर्जनीयः इति प्रथमान्तमत्र। तर्हि शर्परे खरि विसर्जनीयस्य विसर्जनीय एव भवति। तर्हि विसर्जनीयस्य विसर्जनीय एव नाम विसर्गस्य विसर्ग एव भवति इति कथनस्य किं तात्पर्यम्? यदा उच्यते यथावद् वर्तते इत्युक्ते अन्यादृशविकारः न भवति, अन्यादृशः आदेशो वा न भवति इति वक्तव्यम्। अन्यत् न किञ्चित् प्राप्नोति इति तात्पर्यम्। एवं यथा कस्मैचित् लोके उच्यते एवमस्ति, तर्हि भवतः सविधे एवमस्ति, एतदेव भवति इत्युक्ते पुनः नान्यत् इति। तद्वत् विसर्जनस्य विसर्जनीय एव, अतः विसर्जनीयस्य विसर्जनीय एव भवति, तर्हि किं भविष्यति? अन्यत् न किञ्चित् प्राप्नोति। किं न प्राप्नोति तदपि ज्ञातव्यं किल। अतः पश्यन्तु शर्परे खरि विसर्जनीयस्य विसर्जनीयः न तु अन्यत्। किं तस्य फलं? यदा भवद्भिः उच्यते एतस्य एतदेव भवति, तर्हि नियमः जातः खलु एकरीत्या, इदमेव भवति तर्हि नान्यद् भवति, व्यावृत्तिरपि फलं नियमस्य। तर्हि प्रकृते कुत्र व्यावृत्तिः इत्युक्ते कः सरुः
घनाघन क्षोभण इति वर्तते इह यथा यथम सत्वम जिह्वा मूलियश्चन इति तत्र पश्यन्तु कः सरुः एतत् पूर्वम् आगतं सरुः नाम खड्गमुष्टिः इति पूर्वम् आगतं किल उपोः कपो इत्यत्र उपोः कपो च इत्यत्र इदमासीत् तेन वासक्षोमम् इत्यादौ इत्यादिरीत्या अतः कत्सरु इत्यादिषु किं भवति सरुः नाम खड्गमुष्टिः इत्युच्यते खड्गः भवति खलु असिः तस्य ग्रहणाय तत्र एवं रौण्ड् भवति तत्र तदेव सरु इति शब्देन उच्यते तर्हि कः सरुः अत्र पश्यन्तु कः सरु इत्यत्र तकारः वर्तते स च भवति खर् एवम् अनन्तरमस्ति सकारः सः भवति शर् तर्हि शर्परे खरि इदानीं सामान्यतया खर्वर्णमात्रमस्ति इति मन्यता तर्हि तत्र खरि विसर्जनीयस्य सः स्यात् यथा तत्र उक्तम् परन्तु यदा शर्परः खर् भवति तदानीं तु विसर्ग एव तर्हि कः सरु इत्यत्र किं वा प्राप्नुयात् इत्युक्ते सत्त्वं प्राप्नोति विसर्जनीयस्य सः इति सामान्यसूत्रं किल नाम तत्र शर्परे खरि इति नास्ति खर् मात्रमस्ति चेत् पर्याप्तम् अतः खर्वर्णः तकारः वर्तते तर्हि तावन्मात्रेण तत्र सिद्ध्यति इति कृत्वा सत्त्वं तत्र प्राप्नोति घनाघनक्षोभणः इत्यत्र पश्यन्तु कषसंयोगे क्ष इति भवति किल तर्हि ककारः भवति खर् षकारः भवति ष तर्हि खर्परेशरि इत्यत्रापि घनाघनक्षोभणः इत्यत्रापि विसर्ग एव भवति किं तर्हि तत्र प्राप्नोति अन्यद् इत्युक्ते उप्वः कप्पौ च उप्वोः कप्पौ च इति अस्ति तत्र जिह्वामूल्यः प्राप्नोति तदेव तत्र उक्तमासीत् कवर्गे पवर्गे च परे इति किल कवर्गे पवर्गे च परे कुप्वोः इति विसर्ज नाम विसर्जनीयस्य कप्वोः इत्यनेन कवर्गः पवर्गः विवक्षितः आसीत् चिन्ता नास्ति अत्र इदानीमेव खलु आरम्भः अतः कवर्गे पवर्गे च परे विसर्जनीयस्य जिह्वामूल्य भवति इत्युक्तमासीत् जिह्वामूल्य उपद्माने अत्र प्रकृते ककारः अस्ति कवर्गः अतः जिह्वामूल्यः प्राप्नोति स च वार्यते तर्हि उच्यते तत्र विसर्गोऽपि प्राप्नोति किल विसर्ग एव इष्टः इत्युक्ते तत्र जिह्वामूल्यः भवति विसर्गश्च भवति एवं जिह्वामूल्योऽपि विधीयते विसर्गोऽपि विधीयते अपेक्षते तु प्रकृते विसर्गमात्रम् अतः कुप्पो कप्पौ च इति सूत्रं बाधित्वैव अनेन सूत्रेण तत्र विसर्गस्य विसर्ग एव क्रियते तेन जिह्वामूल्यः न प्राप्नोति विसर्गस्तु तत्र इष्यते एव अतः तत् सूत्रमेव बाध्यते अन्यथा किं स्यात् तत्र यथा प्राप्तुं विसर्गः इष्यते इत्युक्ते तस्य बाधनं मा भवतु इति न अन्यथा जिह्वामूल्योऽपि स्यात् किल अतः उच्यते कः सरुः घनाघनक्षोभणः इत्यादिषु इह यथा यथम् इत्युक्ते यथा प्राप्तं यथाक्रमं यथा प्राप्तं यत् प्राप्नोति इति एकत्र सत्त्वं प्राप्नोति एकत्र जिह्वामूल्यः प्राप्नोति तद्द्वयमपि न भवति एतयोः द्वयोः उदाहरणं एवं तस्मात् तदुक्तं स्पष्टं किल एवं सामान्यसूत्रविसर्ग विशेषसूत्र नाम सूत्रं नाम इदानीं किमस्ति सामान्यसूत्रं पश्यन्तु विसर्जनीयस्य सः किं करोति खरिपरे विसर्गस्य इति अत्र खरि मात्रमिति नास्ति खरि इत्यस्य विशेषणमपि अस्ति खरिपरे विसर्जनीयस्य सत्त्वं भवति इति सामान्येन उच्यते परन्तु स एव खर् यदि शर्परः भवति तर्हि तस्मिन् शर्परे खरि अवगतं वा तत्र विशेषणमस्ति सामान्यतया खर् तत्र न गृहीतः एवम् अतः सामान्यः खर् तत्र न गृहीतः अपि तु शर्परः खर् तत्र गृहीतः इति एतस्य अवकाशः न्यूनः तस्य अवकाशः अन्यत्रापि अस्ति यत्र शर्परः खर् नास्ति केवलं खर् वर्तते तत्र तस्य प्रवृत्तिर्भवतु नाम एवम् अतः सामान्यविशेषयोः विशेषेण अनेन तत्सूत्रं बाध्यते
अनन्तरं वाशरि खरवसानियुर्विसर्जनीयः इति तु रेफस्य विसर्गं विदधाति विसर्जनीयस्य स इति सामान्य सूत्रं प्रकृते विसर्जनीयस्य सः तदेव उपन्यस्तं किल आरंभे प्रकरणस्य आदावेव दीक्षितेन तदेव स्मारितं विसर्जनीयस्य सः विष्णुस्त्राता इति अतः सामान्य सूत्रं तद्भवति विशेषतया इदं सूत्रम् एवं तर्हि शर्परे विसर्जनीयः नाम शर्परे खरि एवम् इदानीं स्पष्टम् ओके वा शरी इतः परं सूत्रमस्ति वा शरी शरीपरे विसर्जनीयस्य विसर्जनीयः अत्र तावत् किमस्ति वा शरी इत्यत्र विसर्जनीयस्य इति अनुवर्तते नाम विसर्जनीयस्य सः इत्यस्मात् शर्परे विसर्जनीयः इत्यस्मात् विसर्जनीयः इति अनुवर्तते विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति षष्ट्यन्तं शर्परे विसर्जनीयः इति 8335 भवति तद् 836 भवति अतः इतः विसर्जनीयः इति प्रथमान्तः अनुवर्तते तर्हि विसर्जनीयस्य विसर्जनीयः भवति कदा शरि पूर्वं खरि इति आसीत् इदानीं शरि इति वर्तते तर्हि भेदः आगतः आदौ खरि विसर्गस्य सत्त्वं ततः शर्परे खरि विसर्गस्य विसर्गः इदानीं विसर्गस्य विसर्ग अपेक्षते परन्तु शरि तु विकल्पेन इष्यते इत्यर्थः अवगतं किल तदुच्यते पश्यन्तु शरिपरे शरि इति सप्तमी तर्हि शर्वर्णेषु परेषु एवं तर्हि शरिपरे विसर्जनीयस्य यच्छष्ट्यन्तमनुवृत्तं तत्र विसर्जनीयस्य नाम तस्य स्थाने विसर्गस्य स्थाने इत्यर्थः विसर्जनीयः एव वा स्यात् वा इति अत्र सूत्रे अस्ति विकल्पेन भवति इत्यर्थः उदाहरणं हरिः शेते हरिः शेते पश्यन्तु विसर्जनीयस्य विसर्जनीय एव इति उक्तं किल अतः हरिष्येते इत्यत्र यदा विसर्गस्य विसर्गः क्रियते तदानीम् ओके हरिः शेते इति रूपं यदा विसर्गस्य सत्त्वविधिः भवति तदानीं तु किं कर्तव्यं शुत्वं भवति शुत्वं शुत्वेन शकारः तत्र भवति यथा तत्र पश्यन्तु हरिः शेते नित्यवस्थायां विसर्गः वर्तते किल तर्हि विसर्गस्य स्थाने विसर्गः वक्तव्यः श्रुत्वसन्धिः अस्ति रङ्गप्रियञ्जी तदेव उच्यते आदौ तावत् विकल्पेन अत्र किमर्थं विहितम् इत्युक्ते विकल्पेन आदौ विसर्जनीयस्य विसर्जनीयः एव न किञ्चिदन्यत् इति आदौ सूच्यते परन्तु विकल्पेन किल तत् अतः यदा विसर्गस्य विसर्गः न भवति शरीपरे तदानीं किं स्यात् तदानीं हरिः शेते इति अस्ति किल तर्हि विसर्जनीयस्य सः इति सत्त्वं प्रवर्तते यदा सत्त्वं प्रवर्तते विसर्गस्य सकारः जातः तर्हि हरिस् शेते इति अस्ति हरिस् शेते इति वर्तते इदानीं किं कर्तव्यं स्तोः चुनाश्चु स्तोः चुनाश्चु सकारतवर्गयोः सकारचवर्गाभ्यां योगे सकारचवर्गौ इति कृत्वा प्रकृते सकारः वर्तते सकारेण योगो भवति इति कारणात् सकारस्य स्थाने सकारः जायते हरिष्येते इति रूपं सिद्ध्यति एवं हरिः शेते हरिष्येते इति उदाहरणं शरीपरे विसर्जनीयस्य विसर्जनीय एव वास्यो हरिष्येते हरिष्येते ततः वार्तिककारः आगच्छति यथा तत्र अस्माभिः किं कृतं शर्परे खरि विसर्जनीयस्य विसर्जनीयः तद्वदिदानीं वार्तिककारः कथयति खर्परे अवगतं वा खर्परे शरी वा विसर्गलोपो वक्तव्यः इति खर् तत्रापि तथैव खर्परे इत्युक्ते खर्
परः यस्मादिति खर्परः तस्मिन् खर्परे। तर्हि अन्यपदार्थः कः? शरीति वा शरीति सूत्रे इदं वार्तिकं पठितं। तर्हि खर्परे शरी तु यदा खर्परः शरी शर् भवति तदानीं खर्परे शरी विसर्गलोपः वा वक्तव्यः, विसर्गस्य लोपः वक्तव्यः तत्र। एवं नाम इदानीं पश्यन्तु यद्यत् कार्यं प्राप्नोति सत्वं वा भवतु सत्वम् इत्यादिकं वा लोप इत्यादिकं यद्वक्तव्यं तत् सर्वं विसर्गस्य स्थाने जायमानः विधिः वर्तते। अतः अस्य प्रकरणस्य नाम भवति विसर्गसन्धिप्रकरणं। तत्र खर् परे शरि वा विसर्गलोपो वक्तव्यः, खर्परे शरी वा विकल नाम खर्परे शरी वा विसर्गलोपो वक्तव्यः इति अस्ति विकल्पेन। यतो हि वा शरी इति सम्पूर्णे इदं वार्ति सूत्रे इदं वार्तिकं पठितवतः वार्तिके तत् सर्वम् अनुवर्तते। वा शरी इति तत्र एव इदं वार्तिकं पठितं। तर्हि पश्यन्तु खर्परे शरी वा विसर्गलोपो वक्तव्यः। तर्हि खर्परे शरी विसर्गस्य लोप एव उच्यते। एव यथा तत्र राम स्थाता रामः स्थाता तथा वर्तते। तर्हि इदानीं रामः स्थाता रामः स्थाता रामस्थाता इति वर्तते किल, तत्र खर्परः शर् द्रष्टव्यः शरी इति निमित्तं सप्तमी किल शरीपरे कीदृशशरीपरे खर्परः यस्मात् तथा प्रकृते पश्यन्तु रामः स्थाता इति वर्तते। तर्हि सकारः भवति शर् थकारः भवति खर्। तर्हि खर् परः यस्मात् खर् नाम प्रकृते इदानीं थकारः, खर् नाम थकारः, परः यस्मात् कस्मात् सकारात् तादृश नाम शर्वर्णात् तादृश शर्वर्णे नाम खर् परे शरी वर्णे किं भविष्यति? विसर्जनीयस्य विसर्जनीय एव नाम सोरि विसर्गस्य लोपः भविष्यति। तर्हि विसर्गस्य लोपः इदानीं सोपि विकल्पे यथा वा शरी इति सूत्रम् अनुवर्तते किल इति मया उक्तं तस्मिन् सूत्रे इदं वार्तिकम्। अतः विसर्गलोपो वा वक्तव्यः इत्येव उक्तं वार्तिकवारे। तर्हि रामस्थाता, तर्हि रामः स्थाता इत्यत्र सकारः परत्वेन वर्तते। अतः अत्र पश्यन्तु रामः स्थाता इत्यत्र आदौ विसर्गस्य लोपः क्रियते रामः स्थाता इत्यत्र। एवं विसर्गस्य लोपः वक्तव्यः इत्युक्ते राम स्थाता इति अस्ति। यतः विकल्पेन इदं भवति, एवं विकल्पेन अयं लोपः जायते इति कृत्वा नित्यतया सोरि तत्र किं भवति विसर्गः विसर्गस्य लोपः न जातः खलु, तर्हि रामः स्थाता इत्यस्ति। तर्हि विसर्जनीयस्य सः इत्यनेन सत्वं भविष्यति वा न वा? एवं शरी इति वर्तते किल, तर्हि शरी परे तु विसर्जनीयस्य विसर्जनीय एव इति वर्तते। तर्हि रामस्थाता इति तत्र किञ्चित् भेदः, खर्परे शरी विसर्गलोपः वक्तव्यः। यदा खर्परः शर् शरि खर्परे शरी विसर्गस्य लोपः न भवति तस्मिन् पक्षे, एवं तस्मिन् पक्षे वा शरी इत्यनेन विसर्ग एव भविष्यति इत्यर्थः। तस्मात् रामस्थाता रामः स्थाता। अनन्तरं द्वितीयम् उदाहरणमस्ति हरिस्फुरति हरिः स्फुरति। किं तत्र हरिः स्फुरति हरिः किल हरि
स्फुरति हरी स्फुरति तत्र अत्र पश्यन्त समानास्तिर वर्तते हरि शब्दात् या विभक्ति तत्र इदानीं किं क्रियते खर्परे शरीव विसर्गलोपक्षे तर्हि खर्परः शर् स्फुरति इत्यत्र सकारः भवति खर् सोरि शर् इति खर् परे शरि इत्युक्तं तर्हि खर् परः यस्मात् शर्वर्णादि तर्हि स्फुरति इत्यत्र एवं स्फुरति इत्यत्र अकारः अस्ति किल अतः तस्मात् तत्र खर्परे शरि विसर्गस्य लोपः उच्यते तर्हि हरि स्फुरति इति वर्तते यदा विसर्गलोपः न भवति विकल्पेन तदानीं वा शरि इत्यनेन विसर्ग एव भविष्यति तस्मात् अन्यसूक्तिः नास्ति पक्षे परंतु अन्यदपि प्राप्नोति इति सूचयति पक्षे विसर्गे सत्वे च त्रैरूप्यं पक्षे विसर्गे सत्वे च पक्षे विसर्गे सत्वे च यतो हि वाशरी इति विकल्पेन इत्युक्तं तर्हि यदा विसर्गः न भवति तदानीं किं कर्तव्यं विसर्गः एकत्र भवति सत्वम् एकत्र भवति इति विसर्गे सत्वे च त्रैरूप्यं त्रीणि त्रीणि रूपाणि अत्र भवन्ति एवम् अतः विसर्गलोपाभावपक्षे वाशरि इति विसर्गे सति सविसर्गम् एकसकाररूपं तदुभयधातु सत्वे अस्ति द्विसकाररूपम् इति रूपद्वयं ततश्च लोपपक्ष सिद्धो विसर्ग एक रूप विसर्गेक एकसकाररूप संकलने त्रीणि रूपाणि जातानि ततः इदानीं पौच इति स्मारयति पुनः यतो तत्रापि चाद् विसर्गः इत्युक्तं किम् अतः विसर्गसन्धौ विसर्गसन्धिसम्बद्धं कार्यं तत्र अस्ति इति कारणात् तत् प्रदर्शयति नाम कः करोति पश्यन्तु कः करोति एवम् अनन्तरं कः करोति एकत्र विसर्गः एकत्र एवं किल अतः कुक्वो कप्पौ च इत्यत्र कः करोति कः करोति कः खनति कः खनति कः पचति पचति कः पचति कः फलति कः फलति इति एतादृशरीत्या एवं रूपाणि उच्यन्ते कः प्रश्नः मकारः कुत्र मकारविषये कुत्र मकारः खर्वर्णः मकारविषये नास्ति भोः रामस्थाता इत्यत्र सकारः वर्तते रामः इत्यत्र विसर्गः ततः सकारः सः भवति शर्वर्णः ततः थकारः सः भवति खर् तर्हि खर् परः यस्मात् शरि तादृशरीत्या रामः स्थाता इति वर्तते तत्र विसर्गस्य लोपः विकल्पेन वक्तव्यम् अवगतं वा शिवरामजी अनन्तरं किं पृच्छन्ति तत्र हरिः स्फुरति उदाहरणे सत्त्वं न भवति हरिः स्मरति स्फुरति स्फुरति हरिस्फुरति इत्यत्र अस्ति किल सत्त्वम् तत्र सत्त्वमस्ति अग्रे एव लिखितं खलु कौमुदीकारेण पक्षे विसर्गे सत्त्वे च त्रैरूप्यं नाम एकं तु रूपं भवति हरिष्येते इति यथा अस्माभिः चुत्वसन्धौ पठितम् आदावेव तर्हि रूपम् एकम् एवं नाम सकारघटि द्वितीयं भवति विसर्ग विसर्गे सत्त्वे च त्रैरूप्यम् एवं विसर्गे सत्त्वे च तर्हि विसर्गः भवति सत्त्वं च भवति एवं विसर्जनीस्य सह तदानीं तत्र त्रीणि रूपाणि सम्पद्यन्ते इत्यर्थः